सराणामक्रदस्तस्य पुनः समभिवर्तत। प्रसार्य सस्तौ हनुमान् उत्पपादा अनिलात्मजः। दावुभौ वेगसम्पन्नौ रणकर्म विशारदौ। सर्वभूतमनोग्राही चक्रदुर्युद्धमुत्तमम्। हनुमतो वेद न रक्षोऽसोन्द्रं न मारुतिस्तस्य महोत्मनोन्द्रं। परस्परं निर्विशसौ बभूवतु समेद्यतौ देव समानविक्रमौ। तदस्तु लक्ष्येः विहन्यमाने सरेष्वमोघेषु च सम्पदत्सु। जगाम चिन्तां महतीं महात्मा समाधिसंयोगसमाहितात्मा। ततो मदिं राक्षसराजसूनो चकार तस्मिन् हरवीरमुख्ये। अवध्यतां तस्य कबे समीक्ष्य कथं निगच्छेत् निग्रहार्थम्।